गणेशाय नमः। ॐ श्री दुर्गादेव्यै नमः। अथ प्रथमोऽध्यायः विनियोगः। ॐ प्रथम चरित्रस्य ब्रह्मा ऋषिः, महाकाली देवता, गायत्री छन्दः, नन्दाशक्तिः, रक्तदन्तिका बीजम्, अग्निस्तत्त्वं, ऋग्वेदः स्वरूपम्। श्रीमहाकाली प्रीत्यर्थे प्रथम चरित्र पाठे विनियोगः। ध्यानम्। ॐ खड्गं चक्रगदेषु चापपरिघान् शूलं भुशुण्डिं शिरः, शङ्खं सन्ददधीं करैस्त्रिनयनां सर्वाङ्गभूषावृतां, नीलास्मद्युतिमास्य पाददशकां सेवे महाकालिकां, यामस्तौस्तपिते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच। सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः, निशामय तदुत्पत्तिं विस्तराद् गदतो मम, महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागः, सावर्णिस्तनयो रवेः स्वारोचिषेऽन्तरे पूर्वं चैत्रवंशसमुद्भवः, सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले, तस्य पालयतः सम्यक् प्रजाः पुत्राणि वो रसान्, बभूवुः शत्रवो भूपाः कोला विद्वंसिनस्तदा, तस्य तैर्भवति युद्धम् अतिप्रबलदण्डिनः, न्यूनैरपि शतैर्युद्धे कोला विद्वंसिभिर्जितः, ततः स्वपुरमायातो निजदेशाधिपोऽभवत्, आक्रान्तः स महाभागस्तैस्तदा प्रबलारिभिः, अमात्यैर्बलभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः, कोशो बलं चापहृतं तत्रापि स्वपुरे ततः, ततो मृगया व्याजेन हृतस्वाम्यः स भूपतिः, एकाकी हयमारुह्य जगाम गहनं वनं, स तत्राश्रममद्राक्षेत् द्विजवर्यस्य मेधसः, प्रशान्त स्वापदाकीर्णं मुनिशुष्योपशोभितं, तस्थौ कस्यस्य कालं च मुनिना तेन सत्कृतः, इतस्य तस्य विचिरस् तस्मिन् मुनिवराश्रमे, सोचिन्तयत्तदा तत्र ममत्वाकृष्टचेतनः, मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत्, मद्भृत्यैस्तैरसद्भृत्यैर्धर्मतः पाल्यते न वा, न जाने स प्रधानो मे शूरहस्ति सदा मदः, मम वैरिवशं यातः तान् भोगानुलप्स्यसे, ये ममानुगता नित्यं प्रसादधनभोजनैः, अनुवृत्तिं ध्रुवं तेद्य कुर्वन्त्यन्यमहीभृताम्, असम्यग्व्यवशीलस्तैः कुर्वद्भिः सततं व्ययम्, सञ्चितः सोत दुःखेन क्षयं कोशो गमिष्यति, एतच्चान्यच्च सततं चिन्तयामास पार्थिवः, तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्श सः, सपृष्टस्तेन कस्त्वम्भो हेतुश्चागमनेत्रिकः, सशोक इव कस्मात् त्वं दुर्मना इव लक्ष्यसे, इत्याकर्ण्यवचस्तस्य भूपतेः प्रणयोदितं, प्रत्युवाच सतं वैश्यः प्रशयावनतो नृपम्, वैश्योवाच समाधिर्नाम वैश्योऽहम् उत्पन्नो धनिनां कुले, पुत्रदारैर्निरस्तश्च धनलोभादसाधुभिः, विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनम्, वनमभ्यागतो दुःखी निरस्तश्चाप्तबन्धुभिः, सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां, प्रवृत्तिं स्वजनानां च दाराणां चात्र संस्थितः, किं नु तेषां गृहे क्षेमं मक्षेमं किं न साम्प्रतं, कथं ते किं नु सद्वृत्ता दुर्वृत्ताः किं नु मे सुता। राजुवाच यैर्निरस्तो भुवान् लुब्धैर्पुत्रदारादिभिर्धनैः, तेषु किं भवतः स्नेहम् अनुबध्नामि मानसम्। वैश्युवाच एवमेतद्यथा प्राह भवान् अस्मद्गतं वचः, किं करोमि न बध्नाति
मम निष्ठुरतां मनः यः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानान्नपि महामते यत् प्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मनस्यं च जायते करोमि किं यन्न मनः ते स्वप्रीतिषु निष्ठुरं मार्कण्डेय उवाच ततस्तौ सहितौ विप्र तं मुनिं समुपस्थितौ समाधिर्नाम वैश्योऽसौ स च पार्थिवसत्तमः कृत्वा तु तौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ गता काश्चित् चक्रतुर्वैश्य पार्थिवौ राजुवाच भगवस्त्वामहं पृष्टो मिच्छामेकं वदस्व तत् दुःखाय यन्मे मनसः स्वचित्तायत्ततां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तम अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्तथोज्जितः स्वजनेन च सन्त्यक्तस्तेषु हार्दी तथाप्यते एवमेष तथाहं च द्वावप्यत्यन्तदुःखितौ दृष्टदोषेऽपि विषये मम त्वाकृष्टमानसौ तत्किमेतन्महाभाग यन्मोहो ज्ञानिनोरपि ममास्य च भवत्येषा विवेकानन्दस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयस्य महाभागः याति चैवं पृथक् पृथक् दिवान्धाः प्राणिनः केचित् त्रातावन्धाः तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनो मनुजाः सत्यं किं तु तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञानेऽपि सति पश्येतान् पतङ्गाञ्चावचञ्चुषु कणमोक्ष्यादृतान् मोहात् पीड्यमानानपि क्षुधा मानुषा मनुजव्याघ्रा साभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेतान् किं न पश्यसि तथापि ममतावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पते महामाया हरस्यैषा तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छते तया विसृज्यते विश्वं जगते तच्चराचरं सहसा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धुहेतुश्च सैव सर्वेश्वरेश्वरी राजुवाच भगवन् का हि सा देवी महामायेति यां भवान् प्रभीति कथमुत्पन्ना सा कर्मास्यास किं द्विज यत्प्रभावा च सा देवी यस्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदाम्बर ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्नेति तदा लोके सा नित्यापि विधीयते योगनिद्रां यदा विष्णोर्जगते कारणविकृते आस्तीर्यशेषमभजत् कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतो हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोः स्थितो ब्रह्मा प्रजापतिः दृष्टा तावसुरौ चौग्रौ प्रसुप्तं च जनार्दनौ तुष्टावयोगनिद्रां तामेकाग्रः स्थितः विबोधनार्थाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीं निद्रां भगवतीं विष्णो रतुलां तेजसः प्रभो ब्रह्मोवाच त्वं स्वहा त्वं स्वदा त्वं हि वषट्कारः स्वरात्मिका
सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुचार्या विशेषतः त्वमेव संध्या सावित्री त्वं देवी जननी परा त्वयैर्तद्धार्यते विश्वं त्वयैर्तत्सृज्यते जगत् त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा विशिष्टौ सृष्टिरूपा त्वं स्थितिरूपा च पालने तथा संहृतिरूपान्ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवति महादेवी महासुरी प्रकृतिस्त्वं च सर्वस्य गुणत्रय विभाविनी कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्री त्वमीश्वरीस्त्वं ह्रीस्त्वं बुद्धिर्बोधलक्षणा लज्जा पुष्टिस्तथा तुष्टिस्त्वं शान्तिः शान्तिरेव च खड्गिनी शूलिनी घोरा गदनी चक्रिणी तथा शंखिनी चापिनी बाण भुसुंडी परिघायुधा सौम्या सौम्यतरा शेषा सौम्येभ्यस्त्वति सुंदरी परापराणां परमा त्वमेव परमेश्वरी यच्च किंचित् कचिद् वस्तु सदसदुवाखिलात्मिके तस्य सर्वस्य या शक्तिः सा त्वं किमिस्तु यसे तदा यया त्वया जगत्सृष्टा जगत्पात्यति यो जगत् सोऽपि निद्रावसं नीतः तस्त्वां स्तोतिमिहेश्वरः विष्णुः शरीरग्रहण महमीशानमेव च कारितास्ते यतो तस्त्वां कः स्तोतुं शक्तिमान् भवेत् सा त्वमित्थं प्रभावैः स्वरुदारैर्देवी संस्तुता मोहयेतौ दुराधर्षा वसुरौ मधुकैटभौ प्रबोधं च जगत्स्वामी नीयतामच्युतो लघु बोधश्च क्रियतामस्य हन्तुमेतौ महासुरौ ऋषिरुवाच एवं स्तुता तथा देवी तामसी तत्र वेधसा विष्णोः प्रबोधनार्थाय निहन्तुं मधुकैटभौ नेत्रासि नासिका बाहु हृदयेभ्यस्तथोरसः निर्गम्य दर्शने तस्थौ ब्रह्मणो व्यक्तजन्मनः तस्थौ च जगन्नाथस्तया मुक्तो जनार्दनः एकार्णवेः शयनात् ततः स ददृशे च तौ मधुकैटभौ दुरात्मानौ अतिवीर्यपराक्रमौ क्रोधरक्ते क्षणावन्तुं ब्रह्माणं जनितोद्यमौ समुत्थाय ततस्ताभ्यां युयुधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रहरणो विभुः तावाप्यतिबलोन्मत्तौ महामाया विमोहितौ उक्तवन्तौ वरौ स्मत्तौ प्रियतामिति केशवं श्रीभगवानुवाच भवेतामद्य मे तुष्टौ मम वध्यावुभावपि किमन्येन वरेणात्र एतावद्धिवृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापोमयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवां जहिन यत्रोर्वे सलिलेन परिप्लुता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रे वैचिन्ये जगने शिरसि तयोः एवमेषा समुत्पन्ना ब्रह्मणा सस्तुता स्वयं प्रभावमस्या देव्यास्तु भूयः शृणु वदामि ते ऐं ॐ इति श्री मार्कण्डेय पुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये मधुकैटभवधो नाम प्रथमो अध्यायः।